प्यारे भक्तों, आज बुधवार का दिन गणेश भगवान जी को समर्पित है। आज का यह खास दिन आप सभी को वह लाभ देने वाला है जो आप अपने जीवन में पाना चाहते थे। यदि आज आपको यह वीडियो प्राप्त हुआ है तो आप पर गणेश भगवान की असीम कृपा होने वाली है। आज हम आपको जो मंत्र सुनाने वाले हैं वह मंत्र गणेश भगवान को सबसे अधिक प्रिय है। इस मंत्र से आप अपनी मनचाही इच्छा को आज के दिन ही पूर्ण कर लेंगे। यदि आप अपने जीवन में इस समय पैसा चाहते हैं, परिवार में शांति चाहते हैं, जीवन में नई ऊंचाइयों को छूना चाहते हैं, कारोबार में वृद्धि चाहते हैं, नौकरी में बढ़ोतरी चाहते हैं, तो इस मंत्र का आज के दिन आपको केवल 108 बार जाप करना है। बुधवार का दिन इसलिए भी खास होता है क्योंकि यह दिन सर्वप्रथम पूजनीय श्री गणेश भगवान जी को समर्पित है। यदि आज आपने इनका आशीर्वाद ले लिया तो आपका जीवन धन्य हो जाएगा। किंतु यदि किसी कारण से ऐसा लगे कि गणेश भगवान के इस मंत्र का जाप करने में असमर्थ हैं, तो भी घबराने की आवश्यकता नहीं है। केवल इस मंत्र को अपने मोबाइल में लगाकर आज के दिन 108 बार चलाएं। 108 बार इसे अपने मोबाइल में लगाकर सुनने से भी आपको वही लाभ मिलेगा जो मंत्र को जाप करने से मिलता है। बस आपके मन में पूर्ण श्रद्धा होनी चाहिए। तो चलिए इस मंत्र की शुरुआत करते हैं। सर्वकार्याणि सिद्ध्यन्तु जीवने सदा सुख शांति स्थापयतु। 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 सर्वकार्याणि सिद्ध्यन्तु, जीवने सदा सुख शान्ति स्थाप्यतु। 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 सर्वकार्याणि सिद्ध्यन्तु, जीवने सदा सुख शान्ति स्थाप्यतु।